तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम ಪ್ರಿಯಃ. ಅವರಲ್ಲಿ ಜ್ಞಾನಿಯು ಶ್ರೇಷ್ಠನು, ಅವನು ನನ್ನಿಂದ ದೂರವಾಗುವುದಿಲ್ಲ. ಅವನ ಭಕ್ತಿ ಅನನ್ಯವಾದುದು, ಅವನು ನನಗೆ ಪರಮಪ್ರಿಯನು, ಅವನಿಗೆ ನಾನು ಪ್ರಾಣಪ್ರಿಯನು. Of these, the realized one, who is ever established in me and is devoted only to me, excels. Verily, I am dear to him and he is dear to me. तेषां ज्ञानी नित्ययुक्तः तेषां ज्ञानी नित्ययुक्तः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते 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 तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् प्रियो हि ज्ञानिनोत्यर्थम् प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः अहं स च मम प्रियः अहं स च मम प्रियः प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम ಪ್ರಿಯಃ. ಧನ್ಯವಾದ. ನಮಸ್ಕಾರ. ಶುಭವಾಗಲಿ.